ಶ್ರೀ ಗಣಪತಿ ಅಷ್ಟಸ್ತೋತ್ರ ಶ್ರೀ ಗಣಪತಿ ಅಷ್ಟಸ್ತೋತ್ರವನ್ನು ಶ್ರೀ ಶಾಂತ ಮಹಾಋಷಿ ವಿರಚಿತ ಸಾರ ಎಂಬ ದಿವ್ಯ ಗ್ರಂಥದಲ್ಲಿನ ಹತ್ತು ಅಮೃತ ವರ್ಣಗಳಲ್ಲಿ ಒಂದಾದ ಅಷ್ಟಸ್ತೋತ್ರ ಎಂಬ ಅಮೃತ ವರ್ಣದಿಂದ ಆರಿಸಿಕೊಳ್ಳಲಾಗಿದೆ गन्धानुलिप्तपूर्वाङ्गः सर्वदेवः सदा गणगन्धर्वराजेशो गणगन्धर्वसेवितः गन्धर्वप्रबलार्तिग्नो गन्धर्वगणसंयुतः गन्धर्वादिगुणानन्दो नन्दोऽनन्तगुणात्मकः गच्छराजोथ गच्छेथो गच्छराजनमस्कृतः गच्छप्रियो गच्छगुरु क्रुद्य कृद्यमातुरः ग्रहेन्द्रो ग्रहितो ग्राह्यो ग्रणीर्घुरनादितः पर्जन्यः पीवरः पत्री पीनवक्षाः पराक्रमी गीर्वाणागमसारस्य गर्भो गीर्वाणदेवता गौरीसुतो गुरुवरो गौराङ्गो गणपूजितः गङ्गाप्रियो गङ्गजश्च वाहनादिपुरस्सरः गन्धमादनसंवासो गन्धमादनकेलिकृत् गजास्यो गजकर्णोथा गजराजो गजाननः गजरूपधरो गर्जद्गज योथुदुरध्वनिः गणेशो वरदो देवो द्वादशाक्षरमन्त्रितः सप्तकोटिमहामन्त्रा मन्त्रिताशेषविग्रह ಇತಿ ಶ್ರೀ ಮಹಾಋಷಿ ವಿರಚಿತ ಗಣಪತಿ ಅಷ್ಟಸ್ತ್ರ ಸಂಪೂರ್ಣ